हरि ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वाशन्तमया गिरिशन्ता विचाकशी जामिखुङ्गिरिशन्तस्ते बिभर्घ्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसिः पुरुखं जगत् शिवेन वचसा त्वा गिरिशाच्छवदामसि यथा नः सर्वमिज्जगदयक्ष्मग्गुं सुमना असत अद्य वोच्यदधिवक्ता प्रथमो दैव्योऽभिखक अहिंश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलाः जय चैनग्गो रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखाग्गुहेडयीमहे असौजो वस्रपतिनीलग्रीवो विलोहिताः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जाः सदृष्टो मृडयातिनाः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जय अस्य सतवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो रार्क्न्योर्जाम् जास्यते हस्तैखवाः पराता भगवो वप विज्यं धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्यस्य जा इखव आभुरस्य निखङ्गधिः जाते तिर्मीरुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरसमान् वृणक्तु विश्वताः अथो जयिखुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनिष्ठवग्गुं सहस्राक्षशते खुदे निशीर्यशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उवाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमा न उक्षितं मानो बधिः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखा मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वे खुरीरिखा ज्ञानो वीरान् रुद्रभामिनो वधीरे हविखमन्ताः सदमित्वा हवामहे
ॐ पयः पृथिव्यां पय ओखधि कुपय दिव्यान्तरिक्षे पयोधाः पयस्वतीः प्रदिशाः सन्तु मह्यं पञ्चनद्याः सरस्वती मपेयन्ति सस्रोतसाः सरस्वती तु पञ्चधासो देशे भवत्सरित ऊर्च मे सुदेता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कैकिश्च मे वृष्टिश्च मे जैत्रञ्च मौद्भिद्यञ्च मे यज्ञेन कल्पन्ताम्